आगच्छन्तु संस्कृतप्रदेशे भवतां स्वागतम्। अद्य वयं धातूनां विषये पठामः। तकः पूर्वं तत् भवन्तः मान्यः सविनयं प्रार्थयन्ते यत् संस्कृतप्रदेशे लाइक शेयर सब्सक्राइब कमेंट चेति कुर्वन्तु। धात्वः त्रयः भवन्ति, सकर्मकः, द्विकर्मकः, अकर्मकः। सकर्मकः ते भवन्ति, तेषां कर्मः भवति, यथा गणेशः गीतां पठति। अत्र गीतां पदि इति पद कर्मरूपेण भवति। सकर्मक धात्वः अनेका भवन्ति, यथा गम, पठ, खाद च। धन्यवादः, नमो नमः।